श्री गणेशाय नमः। श्री गणपती अथर्वशीर्ष। ओम भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुमंसस्तनूभिः, यशेम देवहितं यदायुः। ओम स्वस्ति न इंद्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति न साक्षो अरिष्टनेमि, स्वस्ति न बृहस्पतिर्दधातु। ओम शांति शांति शांति। ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलविदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। वृत्तं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयः त्वं चिन्मयः त्वं ब्रह्ममयः त्वमानन्दमयः त्वं सच्चिदानन्दातिथयोऽसि, त्वं प्रत्यक्ष ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तः तिष्ठति, सर्वं जगदिदं लयिमेषति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वापदानि। त्वं गुणात्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वायोगिनो ध्यायन्ति यो नित्यं। त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो। गुणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तर अनुस्वारः परतरः अर्धे तुलसितं। तारेणुरुद्धम् एतत्तं मनुस्वरूपं, गकारो पूर्णरूपम्, अकारो मध्यमरूपम्, बिन्दुरुत्तररूपम्, अनुस्वारः शान्तरूपम्। नादसन्धानं संहिता सन्धि शैषा गणेशविद्या गणकऋषि श्रीगणपतिर्देवता। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि, तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशम् अंकुशधारिणं, रदं च वर्दं हस्तबिभ्राणं मूषध्वजं, रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम्। भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम्, अविर्भूतं च सृष्ट्यागो प्रकृते पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनावरम्। नमो व्रातपतये नमो प्रमथपतये नमो गणपतये नमो अस्तु लंबोदराय एकदन्ताय शिवसुताय श्रीविघ्ननाशिने श्रीवरदमूर्तये नमः। ओम गं गणपतये नमः।